चरकसंहिता निदानस्थानं चतुर्थोऽध्यायः प्रमेहनिदानम्। अथातः प्रमेहनिदानं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। त्रिदोषकोपनिमित्ता 20 प्रमेहा भवन्ति, विकाराश्चापरे अपरिसङ्ख्येयाः। तत्र यथा त्रिदोषप्रकोपः प्रमेहान् अभिनिर्वर्तयति तथा अनुव्याख्यास्यामः। इह खलु निदानदोषदूष्यविशेषेभ्यो विकारविघातभावाभावप्रतिविशेषा भवन्ति। यदा ह्येते त्रयो निदानादिविशेषाः परस्परं नानुबध्नन्ति अथवा कालप्रकर्षादबलीयांसो अथवा अनुबध्नन्ति न तदा विकाराभिनिर्वृत्तिः। चिराद्वा अपि अभिनिर्वर्तन्ते, तनवो वा भवन्ति अयथोक्तसर्वलिङ्गा वा विपर्यये विपरीताः इति सर्वविकारविघातभावाभावप्रतिविशेषाभिनिर्वृत्ति हेतुर्भवत्युक्तः। तत्रेमे त्रयो निदानादिविशेषाः श्लेष्मनिमित्तानां प्रमेहाणाम् आशु अभिनिर्वृत्तिकरा भवन्ति। तद्यथा हायनकयवक चीनकोद्दालक नैषधेत्कट मुकुन्दक महाव्रीहि प्रमोदक सुगन्धकानां नवानाम् अतिवेलम् अतिप्रमाणेन चोपयोगः, तथा सर्पिष्मतान् नवहरेणुमाशसूप्यानां ग्राम्यानुपौदकानां च मांसानां शाकतिलपललपिष्टान्न पायस कृशरा विलेपीक्षुविकाराणां क्षीरनवमद्यमन्दक दधि द्रव मधुरतरुणप्रायाणां चोपयोगः, मृजाव्यायामवर्जनं स्वप्नशयनासनप्रसङ्गः यश्च कश्चिद्विधिरन्योऽपि श्लेष्ममेदोमूत्रसंजननः स सर्वो निदानविशेषः। बहुद्रवः श्लेष्मा दोषविशेषः। बहुबद्धं मेदो मांसं शरीरजक्लेदः शुक्रं शोणितं वसा मज्जा लसिका रसश्चौजः संख्यात इति दूष्यविशेषाः। त्रयाणामेषां निदानादिविशेषाणां सन्निपाते क्षिप्रं श्लेष्मा प्रकोपमापद्यते। प्रागतिभूयस्त्वात् स प्रकुपितः क्षिप्रमेव शरीरे विसृप्तिं लभते। शरीरशैथिल्यात् स विसर्पैः शरीरे मेदसैवादितो मिश्रीभावं गच्छति। मेदसश्चैव बहुबद्धत्वान् मेदसश्च गुणैः समानगुणभूयिष्ठत्वात् स मेदसा मिश्रीभवन् दूषयत्येनत् विकृतत्वात् स विकृतो दुष्टेन मेदसोपहितः शरीरक्लेदमांसाभ्यां संसर्गं गच्छति। क्लेदमांसयोरतिप्रमाणाभिवृद्धत्वात् स मांसे मांसप्रदोषात् पूतिमांसपीडकाः शराविका कच्छपिकाद्याः संजनयति। अप्रकृतिभूतत्वात् शरीरक्लेदं पुनर्दूषयन् मूत्रत्वेन परिणमयति। मूत्रवहानाय च स्रोतसां वंक्षणबस्तिप्रभवाणां मेदः क्लेदोपहितानि गुरूणि मुखान्यासाद्य प्रतिरुध्यते। ततः प्रमेहांस्तेषां स्थैर्यमसाध्यतां वा जनयति प्रकृतिविकृतिभूतत्वात्। शरीरक्लेदस्तु श्लेष्ममेदो मिश्रः प्रविशन् मूत्राशयं मूत्रत्वमापद्यमानः श्लैष्मिकैरेभिर्दशभिर्गुणैरुपसृज्यते वैषम्ययुक्तैः। तद्यथा श्वेतशीतमूर्तपिच्छिलाच्छस्निग्ध गुरुमधुरसान्द्रप्रसादमन्दैः तत्र येन गुणेन एकेनानेकेन वा भूयस्तरमुपसृज्यते तत्समाख्यं गौणं नामविशेषं प्राप्नोति। ते तु खल्विमे 10 प्रमेहा नामविशेषेण भवन्ति। तद्यथा उदकमेहश्च इक्षुवालिकारसमेहश्च सान्द्रमेहश्च सान्द्रप्रसादमेहश्च
शुक्लमेहश्च शुक्रमेहश्च शीतमेहश्च सिकतामेहश्च शनैर्मेहश्च आलालमेहश्चेति। ते 10 प्रमेहाः साध्याः समानगुणमेधस्थानकत्वात् कफस्य प्राधान्यात् समक्रियत्वाच्च। तत्र श्लोकाः श्लेष्मप्रमेहविशेषविज्ञानार्था भवन्ति। अच्छं बहु सितं शीतं निर्गन्धमुदकोपमं श्लेष्मकोपान्नरो मूत्रमुदमेहि प्रमेहति। अत्यर्थमधुरं शीतमीषत्पिच्छिलमाविलं काण्डेक्षुरससङ्काशं श्लेष्मकोपात् प्रमेहति। यस्य पर्युषितं मूत्रं सान्द्रीभवति भाजने पुरुषं कफकोपेन तमाहुः सान्द्रमेहिनम्। यस्य संहन्यते मूत्रं किञ्चित् किञ्चित् प्रसीदति सान्द्रप्रसादमेहीति तमाहुः श्लेष्मकोपतः। शुक्लं पिष्टनिभं मूत्रमभीक्ष्णै यः प्रमेहति पुरुषं कफकोपेन तमाहुः शुक्लमेहिनम्। शुक्राभं शुक्रमिश्रं वा मुहुर्मेहति यो नरः शुक्रमेहिनमाहुस्तं पुरुषं श्लेष्मकोपतः। अत्यर्थमधुरं शीतं मूत्रं मेहति यो भृशं शीतमेहिनमाहुस्तं पुरुषं श्लेष्मकोपतः। मूर्तान् मूत्रगतान् दोषान् अणून्मेहति यो नरः सिकतामेहिनौ विद्यात् तन्नरं श्लेष्मकोपतः। मन्दं मन्दमवेगन्तु कृच्छ्रै यो मूत्रयेच्छनैः शनैर्मेहिनमाहुस्तं पुरुषं श्लेष्मकोपतः। तन्तुबद्धमिवालालं पिच्छिलै यः प्रमेहति आलालमेहिनं विद्यात् तन्नरं श्लेष्मकोपतः। इत्येते 10 प्रमेहाः श्लेष्मप्रकोपनिमित्ता व्याख्याता भवन्ति। उष्णाम्ललवणक्षार कटुकाजीर्णभोजनोपसेविनस्तथातितीक्ष्ण आतपाग्निसन्तापश्रम क्रोधविषमाहारोपसेविनश्च तथाविध शरीरस्यैव क्षिप्रं पित्तं प्रकोपमापद्यते। तत्तु प्रकुपितं तयैवानुपूर्व्या प्रमेहानिमान् 6 क्षिप्रतरमभिनिर्वर्तयति। तेषामपि तु खलु पित्तगुणविशेषेणैव नामविशेषा भवन्ति। तद्यथा क्षारमेहश्च कालमेहश्च नीलमेहश्च लोहितमेहश्च मायिजिष्ठमेहश्च हारिद्रमेहश्चेति। ते षड्भिरेव क्षाराम्ललवणकटुकविस्रोष्णैः पित्तगुणैः पूर्ववद्युक्ता भवन्ति। सर्व एव ते याप्याः संसृष्टदोषमेधस्थानत्वाद्विरुद्धोपक्रमत्वाच्चेति। तत्र श्लोकाः पित्तप्रमेहविशेषविज्ञानार्था भवन्ति। गन्धवर्णरसस्पर्शैर्यथाक्षारस्तथाविधं पित्तकोपान्नरो मूत्रं क्षारमेहि प्रमेहति। मसीवर्णमजस्रंयो मूत्रमुष्णं प्रमेहति पित्तस्य परिकोपेण तं विद्यात् कालमेहिनम्। चाषपक्षनिभं मूत्रमम्लं मेहति यो नरः पित्तस्य परिकोपेण तं विद्यान्नीलमेहिनम्। विस्रल्लवणमुष्णै च रक्तं मेहति यो नरः पित्तस्य परिकोपेण तं विद्याद् रक्तमेहिनम्। मयिजिष्ठोदकसङ्काशं भृशं विस्रं प्रमेहति पित्तस्य परिकोपात् तं विद्यान्मायिजिष्ठमेहिनम्। हरिद्रोदकसङ्काशं कटुकं यः प्रमेहति पित्तस्य परिकोपात् तं विद्याद् हारिद्रमेहिनम्। इत्येते 6 प्रमेहाः पित्तप्रकोपनिमित्ता व्याख्याता भवन्ति। कषायकटुतिक्तरूक्षलघुशीत व्यवाय व्यायाम वमनविरेचनास्थापन शिरोविरेचनातियोग
सन्धारणानशनाभिघात आतपोद्वेग शोकशोणितातिशेक जागरणविषमशरीरन्यासानुपसेवमानस्य तथाविधशरीरस्यैव क्षिप्रं वातः प्रकोपमापद्यते। स प्रकुपितस्तथाविधे शरीरे विसर्पन् यदा वसामादाय मूत्रवहानि स्रोतांसि प्रतिपद्यते तदा वसामेहमभिनिर्वर्तयति। यदा पुनर्मज्जानं मूत्रबस्तावाकर्षति तदा मज्जमेहमभिनिर्वर्तयति। यदा तु लसिकां मूत्राशये अभिवहन् मूत्रमनुबन्धैः लसिकातिबहुत्वाद्विक्षेपणाच्च वायोः खल्वस्यातिमूत्रप्रवृत्तिसङ्गं करोति तदा स मत्त इव गजः क्षरत्यजस्रं मूत्रमवेगं तं हस्तिमेहिनमाचक्षते। ओजः पुनर्मधुरस्वभावं तद् यदा रौक्ष्याद्वायुः कषायत्वेनाभिसंसृज्य मूत्राशयेऽभिवहति तदा मधुमेहं करोति। इमांश्चतुरः प्रमेहान् वातजान् आचक्षते भिषजः महात्ययिकत्वाद्विरुद्धोपक्रमत्वाच्चेति। तेषामपि पूर्ववद्गुणविशेषेण नामविशेषा भवन्ति। तद्यथा वसामेहश्च मज्जमेहश्च हस्तिमेहश्च मधुमेहश्चेति। तत्र श्लोका वातप्रमेहविशेषविज्ञानार्था भवन्ति। वसामिश्रं वसाभं वा मुहुर्मेहति यो नरः वसामेहिनमाहुस्तमसाध्यं वातकोपतः। मज्जानं सह मूत्रेण मुहुर्मेहति यो नरः मज्जमेहिनमाहुस्तमसाध्यं वातकोपतः। हस्तिमत्त इवाजस्रं मूत्रं क्षरति यो भृशं हस्तिमेहिनमाहुस्तमसाध्यं वातकोपतः। कषायमधुरं पाण्डु रूक्षं मेहति यो नरः वातकोपादसाध्यन्तं प्रतीयान् मधुमेहिनम्। इत्येते चत्वारः प्रमेहा वातप्रकोपनिमित्ता व्याख्याता भवन्ति। एवं त्रिदोषप्रकोपनिमित्ता 20 प्रमेहा व्याख्याता भवन्ति। त्रयस्तु खलु दोषाः प्रकुपिताः प्रमेहान् अभिनिर्वर्तयिष्यन्त इमानि पूर्वरूपाणि दर्शयन्ति। तद्यथा जटिलीभावं केशेषु माधुर्यमास्यस्य करपादयोः सुप्ततादाहौ मुखतालुकण्ठशोषं पिपासाम् आलस्यं मलङ्काये कायच्छिद्रेषूपदेहं परिदाहं सुप्तताय चाङ्गेषु षट्पदपिपीलिकाभिश्च शरीरमूत्राभिसरणं मूत्रे च मूत्रदोषान् विस्रं शरीरगन्धं निद्रां तन्द्राय च सर्वकालमिति। उपद्रवास्तु खलु प्रमेहिणान् तृष्णातिसार ज्वरदाहदौर्बल्यारोचकाविपाकाः पूतिमांसपीडकालजीविद्रध्यादयश्च तत्प्रसङ्गाद् भवन्ति। तत्र साध्यान् प्रमेहान् संशोधनोपशमनैर्यथार्हमुपपादयंश्चिकित्सेदिति। भवन्ति चात्र गृध्नुमभ्यवहार्येषु स्नानचङ्क्रमणद्विषं प्रमेहः क्षिप्रमभ्येति नीडद्रुममिवाण्डजः मन्दोत्साहमतिस्थूलमतिस्निग्धं महाशनं मृत्युः प्रमेहरूपेण क्षिप्रमादाय गच्छति। यस्त्वाहारं शरीरस्य धातुसाम्यकरन्नरः सेवते विविधाश्चान्याश्चेष्टाः स सुखमश्नुते। तत्र श्लोकाः हेतुर्व्याधिविशेषाणां प्रमेहाणां च कारणं दोषधातुसमायोगो रूपं विविधमेव च। 10 श्लेष्मकृता यस्मात् प्रमेहाः षट्च पित्तजाः यथा च वायुश्चतुरः प्रमेहान् कुरुते बली। साध्यासाध्यविशेषाश्च पूर्वरूपाण्युपद्रवाः प्रमेहाणां निदानेऽस्मिन्
क्रियासूत्रेण च भाषितम्। इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते निदानस्थाने प्रमेहनिदानं नाम चतुर्थोऽध्यायः।